ह्री श्री गणवदे नमः अविग्नमस्तु श्री महात्रिपुरसुन्दरीये नमः सौन्दर्यलेखरी श्लोकम् 1 शिवस्यज्ञायुक्तो यदि भवति सक्तप्रभविदुम न चे देवं देवो नकलु कुशलस्पन्दितुममहि अदस्वामाराद्यां हरिहरविरिञ्जादिबिरेभि प्रणन्तुं स्तोतुं वा कदमकृतपुण्यप्रभवति युक्तो यदि भवति शक्तः न चेदेवं देवो न खलु कुशलस्पन्दितुमपि हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कदमकृतपुण्यप्रभवति शिवशख्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कदमकृतपुण्यप्रभवति